अथ श्रीमाहेश्वरतन्त्रे एकोनचत्वारिंशं पटलम् पार्वत्युवाच भगवन्देवदेवेश दिव्यज्ञानविशारद अत्याश्चर्यकरी प्रोक्ता कथा ते जीवदुर्लभा प्रादुर्भवन्ति देवेश सर्गेऽस्मिन् देवदानवाः मनुष्यलोकेऽपि च ते सम्भवन्ति यदृच्छया देवाः क्षमार्जवोपेताः दयादाक्षिण्यसंयुताः जितेन्द्रियाजितक्रोधा दम्भमात्सर्यवर्जिताः अलोलुपाः सुशीलाश्च श्रद्धाभक्तिसमन्विताः जिज्ञासवो दृढाभ्यासा वेदशास्त्रार्थचिन्तकाः तेषामपि महादेव तत्त्वमेतत् सुदुर्लभम् किं पुनर्दानवांशानां परद्रोहरतात्मनां नास्तिकानां च धूर्तानां कृतघ्नानां दुरात्मनां वेदार्थदूषकानां च देहादिष्वर्थमानिनां बैडालिकानामक्षपाद शापबिभ्रष्टचेतसां सौगतानां च बौद्धानां दिगम्बरमतस्पृशां जैनमाध्यमिकानां च चार्वाकाणां दुरात्मनां वेदशास्त्रोज्झितानां च न मुक्तिः क्वापि विश्रुता यस्त्वया वासनासर्गस्तृतीयः परिकीर्तितः यदर्थमुपदेशोऽयं तत्त्वज्ञानस्य धूर्जटे अहं तु श्रवणादेव कृतार्थास्मीति मे मतिः प्राप्तिः सम्बन्धविषया नान्यथा तु कदाचन तस्मान्मे श्रवणानन्दो रोचतेतितरां प्रभो अप्राप्यः श्रवणानन्दः पापग्रस्तैर्दुरात्मभिः तस्मात् संश्रोतुमिच्छामि प्रवक्तुं यदि मन्यसे न त्वया सदृशः कश्चित् करुणामृतबारिधिः यत्त्वयोक्तं महादेव सर्वास्ताः कृष्णयोषितः प्रहर्षं परमं जग्मुर्विषण्णा स्वामिनीं विना तत्र मे संशयो जातो देवदेव जगत्पते स्वामिनी खेदमूलं मे कथयस्व यथा तथम् शिव उवाच शृणु देवि प्रवक्ष्यामि स्वामिनी खेदकारणम् नेत्रबन्धात्मिका लीला नीलाद्रिशिखरे कृता तत्रेन्दिरा नाम हित्वा सुन्दरीत्यवदत् प्रियः तदेन्दिरावदद्वाक्यं सुन्दरी न भवाम्यहम् नाम्नाहमिन्दिरा साक्षात् प्रियास्मि प्राणनायक तदा कृष्णो वदद्वाक्यं शृण्वन्तीनां च योषिताम् त्वयीन्दिरे सुन्दरीति भ्रमः सार्वदिको मम ज्ञात्वापि त्वामिन्दिरेति क्षणादेव भ्रमधिया जल्पितं सुन्दरीत्येतन् मयोक्तमवधार्यताम् इत्येतद्वचनं श्रुत्वा सुन्दरी गौरवात्मकं किञ्चित् कलुषचित्ताभूत् सखीमण्डलमध्यतः सर्वाश्वेताशु घटते समःस्नेहप्रियस्य हि सुन्दर्यामधिकं प्रेम हेतुना केन युज्यते सखीनां चापि सर्वासामहमेका वराङ्गना
मत्तः किमधिका जाता सौन्दर्यादिगुणादिभिः। स्वामिनीत्थं विमृश्यस्वे हृदये प्रेमपूरिते, तस्थौ समाहितमतिर्गूहयामास हृद्गतम्। ततो नीलाद्रिशिखरादागत्य मणिसद्मनि प्रियाभिर्वेष्टितस्तत्र संस्थितः पुरुषोत्तमः। तत्र प्रियाभिः सम्प्रश्ने कृते दर्पणमादिशत्, आदाय दर्पणं सख्यस्तर्कयन्त्यो मुदं ययुः। स्वबुद्ध्या सुन्दरी चापि सखी चित्तं समादधे, तत्समाहितमाकर्ण्य प्रसन्नः पुरुषोत्तमः। व्यक्ति कुर्वन् निजं प्रेम प्रोवाच वचनं तदा, अन्वर्थसाध्वीते नाम सुन्दरीति मम प्रियम्। त्वं मे प्राणाधिका चासि सर्वस्वं मे त्वमेव हि, त्वदधीनोऽस्म्यहं साध्वि प्रेमपाशनियन्त्रितः। त्वयोक्तं यन्मयोक्तं तत्त्वदृष्टं तन्मयेक्षितं, यत्त्वयाङ्गीकृतं साध्वि ममाप्यङ्गीकृतं हि तत्। आवयोरन्तरं नास्ति यः करोति स पातकी, इत्यादिवचनं श्रुत्वा सुन्दरी प्रेमसूचकम्। उत्तं भयन्ती भ्रूवल्ली मीषत् कलुषिते क्षणा, वक्रितग्रीव मदवत् स्वामिनी स्फुरिताधरा। एषा सखी सहस्राणां सुन्दरी सुन्दरप्रिया, किं कार्यं विद्यते स्माभिर्गुणरूपविपर्ययात्। सुन्दर्यैव प्रियैका चेद् असुन्दर्यः कथं प्रियाः, भवन्ति सुन्दरस्यास्य मादृश्यौ वामलोचना। एवं वक्रोक्तिमाश्राव्य सखीनां पुरतः प्रियम्, अगमत् सहसोत्थाय निजकेलिगृहान्तरम्। सम्प्रेषयामास तदा कृष्णः कमललोचनः, प्रियामाननिरासार्थं दूतीं नाम्ना कलावतीं। सन्धिकार्यैककुशलां स्मितपूर्वाभिभाषिणीं, सदुक्तिचतुरां धीरां युक्तिवादविचक्षणां। कलावती ततो गत्वा दृष्ट्वा मानवतीं च तां, निजकेलिगृहे रम्ये स्थितामेकाकिनीं रहः। नानामन्त्रप्रयोगैश्च विषवेगं यथाभिषक्, वाक्प्रयोगैरभिनवैर्मानवेगं न्यवारयत्। प्राणादप्यधिके साध्वि किमेतदुचितं प्रिये, त्वं पत्युः प्राणसदृशी पतिः प्राणसमस्तव। सखीवर्गसमस्तोऽपि इन्द्रियाणीव देहिनः, त्वमात्मेव प्रियस्यासि क्व मानावसरस्तव। पूर्णानन्दे पूर्णकामे गिरः प्रियतमे सति, न वक्तुं परुषो योग्यो यथा धूर्ते शठे खले। बिम्बाधरस्फुरणतो भ्रुवोरुत्तम्भनादपि, लौहित्याद्गल्लभित्तेश्च मानस्ते लक्षते गुरुः। अन्तस्तापोष्णनिश्वासो दहत्यधरपल्लवम्, मिथ्याग्लापयसे चाङ्गलतिकां मानबह्निना। दुःसह क्षणविश्लेषः प्रियस्याननपङ्कजम्, अदृष्ट्वा यत्तु जीवेत तस्माच्च मरणं वरम्। सखीनां च सहस्राणि सन्ति यद्यप्यनेकशः,
त्वय्येव रमते चित्तं कौमुद्यामिव शीतगोः मान्यो मानिनिनायकः प्रमदया वाक्यैः सुधासन्निभैर्वाच्यः कोमलपाणिपङ्कजपुटं बद्ध्वाभिवन्द्यः सदा तद्वाक्यं प्रियमप्रियं न हृदये धार्यं सतीनामयं स्वाचारः कथितो मया तमनु किं त्यक्त्वा वृथा तप्यसे किं मानिनि बहूक्तेन कुरु मद्वचनं यथा गाढमान परिक्लिष्टं औदासीन्यं व्रजेत् प्रियः तस्मान्मद्वचने श्रद्धां कृत्वा तन्निकटं व्रज विलम्बेन तु मानोऽयं परां कोटिं गमिष्यति प्रियस्त्वयि प्रयातायामकस्माज्जातकल्मषः हास्यक्रीडारसावेशरहितो वर्तते धुना त्वामाह्वयितुमेवाहं प्रेषितास्मि प्रियेण हि आज्ञापयसि चेत् कान्ते तमेवेहानयाम्यहं शिवो वाच श्रुत्वा कलावती वाक्यं स्वामिनी मानमन्थरा मानाद्रिशिखरात् किञ्चिद् उत्तीर्णा वाक्यमब्रवीत् स्वामिन्युवाच कलावति प्रिय मानो न कदापि मया कृतः सुन्दरी गुणमाहात्म्यश्रवणं मे विषादकृत् मनुते चेत् प्रियस्त्वेकां सुन्दरीं गुणगुम्फितां कलावति तदा कार्यं किमस्माभिः प्रियस्य हि इति मत्वाहमुत्थाय प्राप्तास्मि भवनं रहः सुखी भवतु सुन्दर्या गुणवत्या गुणी प्रियः कलावत्युवाच नाग्रहः सति कर्तव्यस्त्वया सरलनायके नायकाः सन्ति चत्वारः स्वलक्षणविलक्षिताः अनुकूलो दक्षिणश्च धृष्टश्च षठ एव च एकपत्नी व्रतधरः अनुकूल उदीरितः अन्यस्यां बद्धचित्तोऽपि पूर्वस्यां स्नेहगौरवं न त्यजत्येव सततं स च दक्षिणनायकः त्वमेका मम सर्वस्वं नान्या मे कामिनी प्रिया समक्षमेवं वदति परोक्षं योऽपराधकृत् ज्ञातापराधः शपथान् कुरुते गूढचेष्टितः कुटिलं तं विजानीयान्नायकं शठसंज्ञकम् कृतदोषोऽपि निःशङ्कस्ताड्यमानो न लज्जते प्रत्यक्षे स्वपि दोषेषु मिथ्यावाक् धृष्ट उच्यते एवं चतुर्विधेष्वेषु नायकेषु मनस्विनी अनुकूलो दक्षिणश्च कीर्त्यते सौ तव प्रियः न षठोऽयं न धृष्टोऽयं किं मुधा खिद्यसे हृदि इत्युक्ते विस्मयं प्राप्ता पुनः प्राह कलावतीम् इति श्रीमाहेश्वरतन्त्रे उत्तरखण्डे शिवोमासंवादे एकोनचत्वारिंशं पटलम्।